जययोगीश्वर दत्त जययोगीश्वर दत्तदयार् एक जगमा प्रतिपार प्रगट्यो जग कारण निष्चित, ब्रह्मा हरी हरनो अवतार, तारन हार, सुख बाहार सद्गुरु द्विभुज सुमुख ोयि अन्नपूर्णा कर माय शान्तिकमण्डलकरसोहाय क्वाय चतुर्भुज बाहु अनन्तबाहुतु निर्धार आव्यो शरणिबायजान् ऊठ दिगम्बर प्राण सुनी अर्जुन के केरोसात् ऋज्झोपुर्वेतु साक्षात् सिद्धि अपार अन्ते मुक्ते महापदसार कीधो आजे केम विलंब तुजविनमुजनेना आलम्ब विष्णुशर्म द्विजतार्यो एम जम्यु देखी प्रेम जम्ब दैत्य थी देव किधि मेरते त्या तत्खेव विस्तारि मायादितिसु इन्द्रकरे हानाव्योतु एवि सर्व शर्व किधिवर्णवेकोते सुतने काम कि धोये निते निष्कां बोध्यायधुनि परशूराम साध्य देव प्रह्लाद अकाम् એવી તારી કૃપા અગાધ કે મસુની ના કેમસુનેના મારોસાદ દોડ અંતના દેખ અનંત મા કર અથવ ચિશુનો અંત જોયીજ સ્ત્રી સ્નેહ થયો પુત્ર પુત્રેહ સ્મરતું ગામી કલિતાર કૃપાલ તાર્યો ધોબી છે કગમાર પેટપીડથી તાર્યો વિપ્રાહણ શેઠૌાર્યો ક્ષિપ્ર કરે કે મના મારી ભાર જો એક વાર શુષ્ક વાર શુષ્કષ્ઠને પત્ર થયો કેસિન અત્ર જર્જરવંધ્યા કેરા સ્વપ્ન કર્યો સફળતે સુતના કૃત્ન करी दूर ब्राह्मण नो कोढा पूरण एना कोड वन्द्याभे सदुजविदेव हर्युदारित्र्यते ततखेव झालरखायिरिजो एम दिधो सुवर्णघटसप्रेम ब्राह्मणस्त्री नो मृतभरधार किधोस जीवन ते निर्धार पिशाच दूर विप्रपुत्र ऊठाड्योषूर हरिविप्रमद अन्त्यजहात् रक्षो भक्त त्रिविक्रमतात् तन्तु एक, बहु चाड्युश्रीशैले देख एकी साथे आठ स्वरूप धरी देव बहुरूप सन्तोषा निजभक्तसुजात् आपी परचाओ साक्षात् यवनराजनी तारीपीड जातपातनीतनीनचीड रामकृष्णरूपे ते एं किदि लीलाकैते तार्यापत्थरगणिकाव्यात् पशुपङ्खिपनतु जनिसाद् અધમ ઓધારણ તારૂ ગાતાન શાં શાંકા આધિ વ્યાધિપાધી સર્વ સ્મરણમાત્રથી સર્વ મૂઠચોટનાલાગે જાન્મે નરસ્મરણી નિર્વાણ ડાકન શાકનભી સાસુર ભૂતપિશાચોજસુર नासे करी धूप करीधूपगाये जे एम, दत्त सप्रेम, सुधरे बन्नी लोक रहेन् ते निक्याये शोक दासी सिद्धि दासीसिद्धिते निथाय तेना जाय। भावन गुरुवारे स्नितनीं करे बावन सप्रेम यथावकाशे नित्यनियम तेनेकधीनदण्डेयम् एज भंग, भजता नडे मायारङ्ग सहस्रनामी नामी एक दत्तदिगम्बर असङ्गच्छेक् बंधु तु जेदश्वास वार, तारा निर्धार था के ताजा शेष कौन